ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य 17 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं सर्वादौ सूत्रं पठितवन्तः, इको वहे पीलोः इति। इगन्तस्य दीर्घः स्यात् वहे इति तस्य अर्थः, परन्तु पीलुवर्जमेव, नाम पीलु इति शब्दस्य तु न भवति। तत्र ऋषिवहं, कपिवहं, पिण्डवहं, ऋषिवहं कपिवहम् इति उदाहरणद्वयं दृष्टं। प्रत्युदाहरणे तु पिण्डवहम् इति दृष्टं। पुनः पीलुवहम्, अत्र पीलुशब्दस्य निषेधकारणात् पीलु इत्यत्र इगन्तस्य दीर्घः, इगन्तम् अस्ति चेदपि दीर्घः तत्र निषेधकारणान् न जाताः। ततः अस्माभिः वार्तिकं पठितम्, अपील्वादीनामिति वक्तव्यम् इति। तत्र पील्वादिगणे पठिताः शब्दाः दृष्टाः, तेषु च तत्र इगन्तेषु सत्सु, नाम तेषाम् इगन्तानां तत्र वह शब्दे परतः दीर्घो न भवति इत्यपि अस्माभिः दृष्टं। दारुवहम् इति रूपं साधितं। तदनन्तरम् उपसर्गस्य घञ्ञमनुष्ये बहुलम् इति सूत्रं पठितम्। उपसर्गस्य बहुलं दीर्घः स्यात् घयन्ते परे, न तु मनुष्ये इति। तत्र परिपाकः विकल्पेन उदाहरणद्वयम्, अथवा बहुलसामर्थ्यात् उदाहरणद्वयं लब्धम्। निषादः इति तु मनुष्यवाचकः, अतः तत्र दीर्घो न भवति उपसर्गस्य। तत्र व्याख्यात्र प्रतीहारः इति शब्दस्य युक्त्या च सिद्धिः कृता दौवारिकार्थे उपयुज्यते यः प्रतीहारशब्दः। ततश्च तत्र अग्रिमं सूत्रं पठितम्, इकः काशे। इगन्तस्य उपसर्गस्य दीर्घः भवति काशशब्दे परतः इति। तदनन्तरं सूत्रं पठितम् अष्टनसंज्ञायाम् इति। तेन तदेव अष्टन इति शब्दस्य दीर्घः भवति, नाम नलोपानन्तरं दीर्घो भवति उत्तरपदे परतः संज्ञायां गम्यमानायाम्। अष्टापदमिति उदाहरणं तस्य अस्माभिः साधितम्। अष्टावक्रम् इत्यादीनि अपि दृष्टानि। तदनन्तरं चितेः कपिति सूत्रं पठितं। नाम कप्रत्यये परतः चिति इत्यस्य दीर्घो भवति। एकचितीकः द्विचितीकः इति उदाहरणद्वयम् अस्माभिः दृष्टम्। तदनन्तरं नरे संज्ञायाम् इति सूत्रं पठितं। तत्र नरशब्दे परतः विश्वशब्दस्य दीर्घो भवति संज्ञायां गम्यमानायाम् इति। तत्र विश्वानरः इति उदाहरणम् अस्माभिः साधितम्। तदधुना अग्रिमं सूत्रं पठ्यते। एतावान् विषयः 17 पाठस्य आसीत्। इदानीम् अस्माकम् 28 पाठः समासाश्रयविधिप्रकरणस्य भवत्यारब्धः। तत्र सूत्रं वर्तते अग्रिमं, मित्रे चर्षौ इति। मित्रे इति सप्तमीविभक्तेः एकवचनम् अस्ति। ततः परं च इति अपरं पदं वर्तते, अत्र अव्ययपदं। ऋषौ इति ऋषि इति शब्दस्य ईकारान्तपुल्लिङ्गस्य सप्तमीविभक्तेः एकवचनं भवति। तत्र विश्वस्य इत्यस्य अनुवर्तनं वर्तते।
ढ्रलोपे इत्यतः पूर्वस्य दीर्घोणः इति अनुवर्तते। उत्तरपदे इत्यस्य अधिकारः वर्तते, संहितायाम् इत्यस्यापि अधिकारः वर्तते। सूत्रार्थः मूलेनोक्तः, व्याख्यात्रा किमुच्यते तद् द्रक्ष्यामः। कथयति व्याख्याता, मित्रशब्दे परे विश्वस्य दीर्घः स्यात्। नाम मित्रशब्दः यदा परतः भवति तदा विश्व इत्यस्य शब्दस्य दीर्घो भवति इत्युच्यते। तर्हि तत्र सूत्रार्थः स्पष्टः। ऋषौ वाच्ये इत्यर्थः। ऋषौ इत्यपि उक्तं खलु। नाम यः शब्दः निर्मितः भवति, नाम मित्रशब्दे परतः विश्वशब्दस्य दीर्घानन्तरं यः शब्दः अन्वाख्यातः भवति अथवा यस्य व्युत्पादनं कृतं भवति, तेन तत्र सः शब्दः ऋषिवाच्यः स्यात्। नाम ऋष्यर्थः, कस्यचित् ऋष्यर्थस्य तत्र अर्थः तत्र गम्यमानः स्यात् इति। एवं किल। अत्र ऋषिशब्दे परतः विश्वशब्दस्य दीर्घः भवति इति न शङ्कनीयं। मित्रशब्दे परतः एव विश्वशब्दस्य दीर्घो भवति इत्येव अत्र अर्थः, ऋष्यर्थे गम्यमाने इति। कुतः? व्याख्यानात्। संज्ञानुरोधात् अथवा लक्ष्यानुरोधात्। लक्ष्यं तथा वर्तते, नाम साधनीयम् अस्माभिः तथा वर्तते इति। अतः तदेव अत्र कथं विग्रहः दर्शनीयः इति चेत्, विश्वं मित्रं यस्य सः विश्वामित्रः। तर्हि विश्वसु मित्रसु इति अलौकिकविग्रहः, तदनन्तरं प्रातिपदिकसंज्ञा सुब्लुक्, समासः आदौ अनेकमन्यपदार्थे इत्यनेन। प्रातिपदिकसंज्ञा सुब्लुक् विश्वमित्र इत्यवस्थायां तत्र मित्रे चर्षौ इत्यनेन सूत्रेण मित्रशब्दे परतः विश्व इत्यस्य शब्दस्य दीर्घः, तत्रापि अलोन्त्यस्य इति परिभाषया अन्त्यस्य दीर्घः भवति। अतः विश्वा मित्र इति लभ्यते। सुप्रत्ययः सस्य ऋत्वविसर्गे सति विश्वामित्रः इति उदाहरणं सिद्धं भवति। अग्रे कथयति, प्रत्युदाहरणं कथयति। प्रत्युदाहरणविचारः व्याख्यात्रा न कृतः, मूले उच्यते ऋषौ किम् इति। नाम ऋष्यर्थः गम्यमानः भवति, अन्यथा न भवेत्। तर्हि तत्र उच्यते विश्वमित्रो माणवकः इति। नाम विश्वं मित्रं यस्य सः इत्यादि विग्रहे तत्र कस्यचित् माणवकस्य कृते उच्यते, अथवा माणवकस्य इदं नाम अपि भवितुम् अर्हति, नास्ति क्लेशः। परन्तु माणवकः न ऋषिः, सः तु अधुना बालः। यदि ऋषिणा तेन भाव्यं तर्हि तु इतोपि तपः कर्तव्यं वर्तते। समाजे स्वकीयं प्रामाण्यम् अथवा ऋषित्वं तेन प्रतिपादनीयं स्यात्। अतः माणवकावस्थायां तु ऋषित्वं न भवति। अतः अयं माणवकः तत्र ऋषिर्नास्ति इति कृत्वा, नाम ऋष्यर्थः अत्र अस्य माणवकस्य गम्यमानः नास्ति इति कृत्वा दीर्घोऽपि न भवति, विश्वमित्रः इत्येव उच्यते। एवं किल इति एतावान् विशेषः सूत्रस्थः। अग्रे अत्र पठ्यते वार्तिकं। वार्तिकं भवति एवं, किमुच्यते? शृणोदन्तद्रष्ट्रा कर्णकुन्दवराहपुच्छपदेषु दीर्घो वाच्यः इति। तत्र शुनः इति श्वन् इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति। ततः द्वितीयं पदं भवति दन्तदंष्ट्रा कर्णकुन्दवराहपुच्छपदेषु
कुन्दवराहपुच्छपदेषु इति। कथं विग्रहः? दन्तश्च दंष्ट्रा च, आकारान्तस्त्रीलिङ्गः सः शब्दः दंष्ट्रा इति। कर्णश्च कुन्दश्च वराहश्च पुच्छञ्च पदञ्च। दन्तदंष्ट्राकर्णकुन्दवराहपुच्छपदेषु अथवा दन्तदंष्ट्राकर्णकुन्दवराहपुच्छपदानि तेषु कुन्दवराहपुच्छपदेषु इति। अत्र सप्तम्यन्तं पदम् एवं किल। सप्तम्यन्तं पदं यदि तर्हि तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्र उपतिष्ठते। निमित्तसप्तमी एषा। कस्य दीर्घः वाच्यः? श्वन् इति शब्दस्य दीर्घः वाच्यः। शुनः इति तत्र षष्ठी अतः। केषु परेषु वाच्यः नाम एते शब्दाः यदा परतः भवन्ति तदा वाच्यः। कथयति व्याख्याता अपि पश्यन्तु। श्वन् शब्दस्य दन्तादिषु परतः दीर्घः इत्यर्थः इति। अस्तु, पूर्वपदं तु अत्र समानं भविष्यति सर्वेषु अपि उदाहरणेषु श्वन् इति। उत्तरपदं तावत् अत्र उत्तरपदत्वेन अत्र ये परिगणिताः तेषु भविष्यति। प्रथमम् उदाहरणं, प्रथमं शब्दञ्च आदाय नाम उत्तरपरतः उत्तरपदत्वेन परिगणितेषु प्रथमं शब्दमादाय उदाहरणस्य सिद्धिं कुर्मः। प्रथमः शब्दः तत्र दन्तशब्दः वर्तते। कथं विग्रहः? शुनः दन्तः। रूपं किं साधनीयं? रूपं साधनीयं श्वादन्तः इति। तर्हि शुनः दन्तः इति विग्रहः, लौकिकविग्रहः। श्वन्नस् दन्तसु इति अलौकिकविग्रहः। षष्ठीसमासः प्रातिपदिकसंज्ञा सुविलुक एवं किल। तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण नकारस्य लोपः भवति। श्वदन्त इति लभ्यते। तदनन्तरं शुनोदन्तदंष्ट्राकर्णकुन्दवराहपुच्छपदेषु दीर्घो वाच्यः इत्यनेन वार्तिकेन दन्तशब्दे परतः श्व इत्यत्र वकारोत्तरवर्ती यः अकारः तस्य दीर्घो भवति। एवं किल। अतः अत्र श्वादन्त सुप्रत्ययः सस्य ऋत्वविसर्गे सति श्वादन्तः इति रूपं सिद्ध्यति। एवं खलु। न च अत्र नलोपः असिद्धः वाच्यः। कुतः? नलोपः सुप्स्वरसंज्ञातु विधिषु इत्यनेन सुप्स्वरसंज्ञादिविधिष्वेव तत्र नलोपः असिद्धः, अत्र तु सिद्धः एव अस्ति। अतः वकारोत्तरवर्तिनः अकारात् परः दन्तशब्दः लभ्यते एव। अतः दीर्घः निर्बाधः, अर्थात् दीर्घः भवितुम् अर्हत्येव इति। अग्रे किं कथयति मूले? इत्यादि नाम इत्यादीनि रूपाणि सन्ति। तर्हि अन्यानि रूपाणि अस्माभिः चिन्तनीयानि, निर्मेयानि इत्यर्थः। अग्रे शब्दः वर्तते दंष्ट्रा इति। दंष्ट्रा इति आकारान्तः नाम टाबन्तः अपि शब्दः वर्तते स्त्रियां। कथं विग्रहः? शुनः दंष्ट्रा। दंष्ट्रा नाम अस्माकं ज्ञानदन्तः भवति खलु। अर्थात् वयं यैः दन्तैः प्राधान्येन भोजनादीनां खाद्यपदार्थानां चर्वणं कुर्मः ते दन्ताः। एके दन्ताः तु भवन्ति पुरतः विद्यमानाः, तेन ज्ञानदन्ताः। तत्र हिन्दीभाषायां दाढ् इत्युच्यते। संस्कृतेन ज्ञानदन्तः इति अपि व्यवहारः क्वचित् श्रुतः। तस्य तदर्थं विशिष्य कश्चन शब्दः तु चिन्तनीयः, अथवा दन्तः इत्यनेनैव व्यवहारः कदाचित् स्यात्। परन्तु शब्दः अस्ति एव खलु दंष्ट्रा। अहमेव भ्रान्तः। तदर्थं शब्दः वर्तते दंष्ट्रा इति।
अस्तु। हा, तर्हि शुनः दंष्ट्रा पूर्ववत् सर्वापि प्रक्रिया वर्तते। षष्ठीसमासादिकं श्वादंष्ट्रा इति सुप्रत्ययः हल्ङ्यादिन तस्य लोपः श्वादंष्ट्रा इति सिद्ध्यति। एतत् शब्दविषये व्याख्याता विशेषं कथयति, पश्यन्तु। दीर्घान्तः एव दंष्ट्रा शब्दः वार्तिके पठ्यते इति केचित्। नाम दंष्ट्रा इति शब्दः दीर्घान्तः नाम टाबन्तः एव पठितः अस्ति इति केचन आचार्याः कथयन्ति। ह्रस्वान्तः इति अन्ये केचन आचार्याः तत्र अयं शब्दः ह्रस्वान्तः वर्तते इत्यपि कथयन्ति। तत्र ह्रस्वान्तश्चेत् तर्हि तु श्वादंष्ट्रः इत्यपि उदाहरणं भवितुमर्हति। कुतः? यतः दंष्ट्र शब्दः स्त्रीलिङ्गे अपि वर्तते टावन्तः, पुल्लिङ्गे अपि वर्तते अकारान्तः। कोशेषु उभयोः अपि दर्शनं भवति। अतः अग्रे किं कथयति? बहुव्रीहिरयं नाम अत्र बहुव्रीहिसमासः वर्तते। तच्च अस्माभिः दृष्टमेव। अग्रे कः शब्दः वार्तिके? कर्णशब्दः। तर्हि शुनः कर्णः, श्वाकर्णः पूर्ववत् षष्ठीसमासादिकं दीर्घः श्वाकर्णः इति रूपं सिद्ध्यति। तदनन्तरं कुन्दशब्दः वर्तते। कुन्दः नाम मुखे विद्यमाना लाला, यः मुखरसः यदा शुनकाः जिह्वां बहिः निस्सार्य घर्मकाले वेगेन जिह्वां चालयन्ति यदा, नाम श्वासोच्छ्वासं मुखेन कुर्वन्तः जिह्वां मुखे बहिः यदा स्थापयन्ति तदा तेषां जिह्वया लालाविशेषः स्रवति। सः कुन्दशब्देन व्यवह्रियते। अथवा अन्येषामपि सः कुन्दत्वेन तस्य व्यवहारः भवितुमर्हति। मानवादीनामपि कोशः द्रष्टव्यः। अतः शुनः कुन्दः श्वाकुन्दः, कुन्दशब्दे परतः दीर्घो भवति। अग्रिमः शब्दः वराहशब्दः वर्तते। तत्र तु षष्ठीसमासः आश्रयितुं न शक्यते। तत्र श्वावराह इव, यथा पुरुषः व्याघ्र इव, पुरुषव्याघ्रः तद्वत् अत्रापि श्वावराह इव उपमितं व्याघ्रादिभिः सामान्याप्रयोगे इत्यनेन समासः अवगन्तव्यः। अतः श्वावराह इव इति विग्रहे तत्र तदेव समासः प्रातिपदिकसंज्ञासु ब्लुकि श्व न लोपादिकं विधाय श्ववराह इति यदा लभ्यते तदा तत्र दीर्घः श्वावराह इति। नाम तस्य आकृतिः वा अथवा शुनकस्य तथा लक्षणानि वा अथवा वराहवत् शुनके बलादिकं सर्वं दृष्ट्वा एवमत्र उपमा क्रियते। अतः वराहशब्दे परतः दीर्घः श्वावराहः इति। तदनन्तरं पुच्छशब्दः अस्ति अग्रिमः वार्तिके। तत्र शुनः पुच्छं पूर्ववत् षष्ठीसमासादिकं श्वपुच्छ दीर्घो भवति। श्वापुच्छ सु तस्य अं पूर्वरूपादिकं विधाय श्वापुच्छम् इति सिद्ध्यति। तदनन्तरं शुनः पदं, पदं नाम तस्य पादः यः भवति तद्। अतः तत्र तदेव षष्ठीसमासादिकं विधाय श्वपद इत्यवस्थायां पदशब्दे परतः श्व इत्यस्य भवति दीर्घः, श्वापद इति सिद्ध्यति। सु अं श्वापदम् इति रूपं सिद्ध्यति। श्वापदः इति कथयति एषः व्याख्याता। पुंलिङ्गत्वं तु पदशब्दस्य द्रष्टव्यं। पदशब्दः नपुंसकलिङ्गे प्रसिद्धः, तथापि कोशः द्रष्टव्यः। अस्तु, अग्रे किमपि कथयति। किं कथयति? श्वपुच्छं
अवनामित श्वपुच्छम् अवनामितम् इत्यसाध्वेव क्वचित् प्रयोगः कृतः स्यात्। काव्यादिषु वा अथवा कश्चन प्रसिद्धः क्वचित् प्रयोगः पठितः स्यात् व्याख्यात्र। श्वपुच्छम् अवनामितम्, अवनामितमिति णिजन्तः प्रयोगः, नाम अवनमनं कारितं कस्य, श्वपुच्छस्य इति। अतः श्वपुच्छम् अवनामितम् नाम इति असाधु एव, नाम इति प्रयोगस्तु असाधुः एव। कुतः? तत्र वार्तिकेन साक्षात् तत्र दीर्घः विहितः इति कृत्वा पुच्छशब्दे परतः ह्रस्वः न प्रयोक्तव्यः। श्वपुच्छम् इति न वक्तव्यं, श्वापुच्छम् इत्येव वक्तव्यं। शृणोदन्तदंष्ट्राकरणकुन्दपराः पुच्छपदेषु दीर्घो वाच्यः इति अस्माकं सविधे वार्तिकम्। समीचीनम्। अस्तु इति कानिचन दीर्घविधायकानि सूत्राणि उक्त्वा अधुना पुनः णत्वप्रकरणं प्रविशति। पूर्वं कानिचन णत्वविधायकानि सूत्राणि उक्तानि। किं णत्वविधायकं किं सूत्रमुक्तमासीत्? तत्र वनं पुरगा मिश्रका सिद्ध्रका सारिका कोटराग्रेभ्यः चतुर्थपादस्य, नाम अष्टमाध्यायस्य चतुर्थपादस्य चतुर्थं तत् सूत्रम्। इदानीं ततः अग्रिमं सूत्रं कथयन्नस्ति, तत् पञ्चमं सूत्रं भवति। तत् पञ्चमं सूत्रम् एवं भवति। कथं? प्रनिरन्तश्चरे क्षुप्लक्षाम्रकार्षखैरपीयूक्षाभ्यो संज्ञायामपि। पुनः पठामि। प्रनिरन्तश्चरे क्षुप्लक्षाम्रकार्षखदिरपीयूक्षाभ्यो संज्ञायामपि इति। अत्र सूत्रार्थः कर्तव्यः। ततः पूर्वम् अस्य पदच्छेदः द्रष्टव्यः अस्माभिः, विग्रहादिकं च कर्तव्यम्। सूत्रे त्रीणि पदानि सन्ति। प्रथमं पदं वर्तते प्रनिरन्तश्चरे क्षुप्लक्षाम्र त्रीणि पदानि न सन्ति किल। पदानि अत्र व्याख्याता किं कथयति किञ्चित्। प्रनिर अन्तरशर इक्षु प्लक्ष आम्रकार्ष खदिरपीयूक्षा इत्येतेभ्यः पीयूक्षाभ्यः सत्यं सम्यक् त्रीणि एव पदानि सन्ति। प्रथमं पदं भवति प्रनिरन्तश्चरे क्षुप्लक्षाम्रकार्ष्यखदिरपीयूक्षाभ्यः इति प्रथमं पदं, समस्तपदं, प्रथमाविभक्तेः बहुवचनान्तं भवति। असंज्ञायाम् इति सप्तम्यन्तं पदं भवति। अपि इति अव्ययपदम् अस्ति। तत्र प्रनिरन्तश्चरे क्षुप्लक्षाम्र इत्यत्र पञ्चमी उक्ता खलु प्रथमे पदे। अतः तस्मादित्यरस्य इति परिभाषायाः उपस्थितिः भवति। एवं किल? पञ्चमी एव, अतः पश्यामः। तदनन्तरम् असंज्ञायाम् इत्युक्तं खलु। न संज्ञा असंज्ञा तस्याम् असंज्ञायां नै तत्पुरुषसमासो भवति। एवं किल? तदनन्तरं तत्र अपि इति अव्ययम् अस्ति। अस्तु, अनुवर्तनं कस्य भवति? वनगिर्योः संज्ञा नैव, वनं पुरगा मिश्रका सिद्ध्रका इत्यस्मात् तत्र वनम् इति अनुवर्तते। तत्र प्रथमा नाम षष्ठ्यर्थे प्रथमा अस्ति इति अस्माभिः पूर्वं पठितमेव। व्यत्ययेन सा प्रथमा भवति। ततः पूर्वपदात् संज्ञायामगः इत्यस्मात् सूत्रात् पूर्वपदात् इति आयाति।
अट्कुवाङ्नुं यवायेपि इति अनुवर्तते। रसाभ्यां नोणः इति अनुवर्तते। संहितायाम् इत्यस्य च अधिकारः अस्त्येव। किं कथयति व्याख्याता? प्रनिर् अन्तर शर इक्षु प्लक्ष आम्र कार्श्य खदिर पीयूषा। पीयूषा इति टावन्तः शब्दः। इत्येतेभ्यः इत्यर्थः। समीचीनम्। एते शब्दाः तत्र सूत्रस्य प्रथमपदे पठिताः वर्तन्ते। तेभ्यः परतः अथवा तेभ्यः परस्य, मूले पश्यन्तु, एभ्यः वनस्य अणत्वं स्यात्। एभ्यः परस्य इति, परस्य कुतः? तस्मात् इत्युत्तरस्य, नाम इति एतेभ्यः परस्य, परः वनशब्दः अपेक्षितः। तर्हि तत्र न च इदं शङ्कनीयं यत् आदेयः परस्य इत्यनेन परस्य यद्विहितं तत् तस्य आदेयः भवतु इति। तस्याः परिभाषायाः अत्र प्रवृत्तिः नास्ति। कुतः नास्ति? यतोहि तत्र वन इत्यस्य आदिः कः? वकारः। वकारस्य णत्वं न विधीयते। रसाभ्यां नोणः इत्युच्यते। नकारस्यैव नकारः भवति। वकारस्य णत्वं न भवितुम् अर्हति। नकारस्यैव णत्वं भवति। अतः आदेः परस्य इति परिभाषा अत्र रसाभ्यां नोनस्समानपदे इति अधिकारबलात् प्रवृत्ता न भवति। वकारस्य स्थाने णत्वं न भवति, अपि तु नकारस्य एव णत्वं भवति इति यद्यपि अत्र नोक्तं, बुद्धौ आगतम्, अतः उक्तम्, उपस्थापितं भवतां पुरतः। अस्तु। सूत्रार्थः कश्चन उक्तः। एभ्यः वनस्य णत्वं स्यात्। अग्रे कथयति वनं पुरगा इत्यतस्तदनुवृत्तेः इति भावः। नाम वनस्य इति कुतः अनुवृत्तं? वनं पुरगा मिश्रका इत्यतः तस्य अनुवृत्तिः आगता। तत्र च प्रथमाषष्ठ्यर्थे इति अस्माभिः पठितमेव। नाम वनस्य यः नकारः तस्य स्थाने इत्यर्थः। सा च अवयवषष्ठी। यस्याः षष्ठ्याः अर्थे तत्र प्रथमा उक्ता वर्तते। सा षष्ठी अवयवषष्ठी। कुतः? यतः वन इति शब्दः यः वर्तते तस्य यः नकारः, पुनः तस्य नकारस्य स्थाने णकारः भवति इति अर्थः कुतः लभ्यते? रसाभ्यां नोणः। रसाभ्यां नोणः इत्यतः नः इति षष्ठ्यन्तं यदनुवर्तते तत् सा षष्ठी तु स्थानषष्ठी, स्थाने योगाषष्ठी। अतः नकारस्य स्थाने भवति इति भेदः अपि बुद्धौ स्थापनीयः। अस्तु। उदाहरणं किमस्ति? प्रवणम् इति कथयति। प्रकृष्टं वनम् इति विग्रहः। प्रादिसमासः इति उच्यते। प्रादिसमासः केन? कुगतिप्रादयः इत्यनेन प्रवनसु इति अलौकिकविग्रहः भवति। तदनन्तरं कुगतिप्रादयः इति समासः प्रातिपदिकसंज्ञा सुबुलुक्। प्रवन इत्यवस्थायां प्रनिरन्तश्शरेक्षु प्लक्षाम्रकार्षखदिरपीयूक्षाभ्यो संज्ञायामपि इत्यनेन सूत्रेण वन इत्यस्य नकारस्य णकारः भवति। अतः प्रवण, ततः सुप्रत्ययः अम् पूर्वरूपादिकं विधाय प्रवणम् इति सिद्ध्यति। ततः परतः द्वितीयः शब्दः कः वर्तते सूत्रे? अन्तः इति खलु। तस्य उदाहरणं तु मूलेनोक्तं। साक्षात् कार्ष्यशब्दात् परतः वनशब्दस्यैव उदाहरणं कथयन्नस्ति मूलकारः, परन्तु वयं तु सर्वाणि अपि उदाहरणानि द्रक्ष्यामः इति।
एवं किल। कुतः साक्षात् कार्षशब्दम् एव गृह्णाति, प्राक्तनस्य शब्दस्य तत्र ग्रहणं कुतः न कृतवान्, अविशेषेण एव प्रायः इत्येव चिन्तयामि। व्याख्यात्रापि तत्र चर्चा न कृता। अस्तु, वयं तु साधयामः उदाहरणानि। द्वितीयः शब्दः भवति तर्हि अन्तर्शब्दः। तत्र उदाहरणं किं साधनीयम्? अन्तर्वणम् इति। तत्र अन्तः इति अव्ययं, तर्हि नाम अन्तः वनस्य इति वा विग्रहः तत्र आश्रयणीयः। तथा चेत् वनशब्दस्य राजदन्तादिगणे अन्तर्भावं कृत्वा कयाचित् युक्त्या तत्र तस्य परनिपातः वक्तव्यः। एवं किल। अथवा अव्ययीभावः अपि कर्तुं शक्यते। अव्ययीभावः यदि, तर्हि विग्रहः कथं? वने तावदेव। यतः अत्र अव्ययं यत् स्वीकृतम् अस्माभिः अन्तर् इति, तद् विभक्त्यर्थे स्वीकर्तुं शक्यते अत्र। अतः अव्ययं विभक्तिसमीपसमृद्धि इत्यनेन समासः वक्तुं शक्यते वनम् इत्यनेन सह। अतः अन्तर्वनं न, परन्तु ततः पूर्वं मया इतोपि त्यक्तं खलु। नि इति अस्ति खलु, निर् इति अस्ति, तस्य उदाहरणं खलु द्रष्टव्यम् अस्माभिः। तर्हि निर्वणम् इति आदौ साधनीयं। वयं क्रमशः एव गच्छामः। सूत्रकारेण ग्रन्थकारेण यदुदाहरणमुक्तं तस्मिन् उदाहरणे पश्चात् चिन्तनं करिष्यामः। वयं क्रमशः गच्छामः। अस्तु, तर्हि अन्तर्शब्दादपि पूर्वं कः शब्दः? निर् इति शब्दः। तत्र विग्रहः कथं? निर्गतः वनात् इति। तत्र निरादयः क्रान्ताद्यर्थे पञ्चम्या इत्यनेन वार्तिकेन तत्पुरुषसमासः ज्ञातव्यः। तर्हि तदेव समासः प्रातिपदिकसंज्ञासु ब्लुक् इत्यादिकं विधाय निर्वन इति लभ्यते। निर्वन इत्यत्र प्रनिरन्तश्शरेक्षुप्लक्षाम्रकार्षखदिरपीयूक्षाभ्यो संज्ञायामपि इत्यनेन सूत्रेण तत्र णत्वं भवति। अतः निर्वणम् इति रूपं सिद्ध्यति। तदनन्तरम् अन्तर्वणम् इति। तत्र अव्ययीभावसमासः, नाम अन्तर् इति अव्ययं वर्तते, अतः रेफान्तम् अव्ययम्। अतः तत्र वने इति लौकिकविग्रहः वक्तव्यः। तदनन्तरम् वने इति अश्वपदविग्रहः। तदनन्तरम् अन्तर्वनसु, यथा अधिहरि इति रूपं साधितं तद्वद् अत्रापि भेदः अयमेव, अस्य अकारान्तता वर्तते। अतः नाव्ययीभावादतों तु पञ्चम्याः इत्यनेन सुपः लुक् न भवति, अपि तु तस्य स्थाने अमादेशः भवति। अतः अन्तर्वणम् इति रूपं सिद्ध्यति। अन्तर्शब्दानन्तरं कः शब्दः वर्तते? सूत्रे शर इति। तत्र शरवणम् इति उदाहरणं भवति। शराणां वनं शरवणम् इति। षष्ठीसमासः प्रातिपदिकसंज्ञादिकं विधाय शरवन इत्यवस्थायां प्रनिरन्तश्शरेक्षुप्लक्षाम्रकार्षखदिरपीयूक्षाभ्यो संज्ञायामपि इत्यनेन णत्वं शरवणम् इति। सर्वत्र वयं पश्यन्तः स्मः अत्र यत् सर्वत्रापि णत्वं कर्तुं निमित्तं यद् वर्तते तत् पूर्वपदे वर्तते। अतः पूर्वपदस्थात् निमित्तात् परस्य वनशब्दस्य नकारस्य णत्वम् अस्माभिः क्रियमाणं वर्तते, तदपि स्मर्तव्यम्। एवं किल। शर इति शब्दानन्तरम्
इक्षुशब्दः वर्तते सूत्रे, अवधानेन पश्यन्तु। तत्र कथं विग्रहः? इक्षूणां वनम् इति विग्रहः, एवं खलु? तदेव इक्षुवन इति लभ्यते सर्वान्ते समासादिकं विधाय। तत्र इक्षु इत्यत्र षकारः वर्तते, नकारस्य णत्वं कर्तुं कारणं, परन्तु पूर्वपदे अस्ति, अतः एतेन सूत्रेण णत्वम् उच्यते, एवं किल? अतः तत्र इक्षुवण, सु अं पूर्वरूपम् इक्षुवणम् इति रूपं सिद्ध्यति। इक्षुवनं न कदापि वक्तव्यम्, इक्षुवणम् इति वक्तव्यम्। तदनन्तरं प्लक्षशब्दः वर्तते, एवं खलु? प्लक्ष अपि वृक्षविशेषः भवति खलु? तद्विषये व्याख्यात्रा अथवा मूले किमपि उक्तं वा? नोक्तम्, एवं किल? तर्हि वयं तस्य उदाहरणं द्रक्ष्यामः। प्लक्षाणां वनं प्लक्षवणं, प्लक्षः वृक्षविशेषः एव, अतः तत्र तदेव षष्ठीसमासादिकं विधाय प्लक्षवन इति आयाति, अणत्वं भवति, प्लक्षवणम् इति रूपं सिद्ध्यति। तदनन्तरं सूत्रे शब्दः भवति आम्रशब्दः, एवं वा न वा? आम्राणां वनम्, अत्रापि आम्र नाम तदेव षष्ठीसमासादिकं विधाय आम्रवन इति लभ्यते। प्रनिरन्तश्चरेक्षु प्लक्षाम्र इत्यादिना सूत्रेण दीर्घो भवति, तत्र वन क्षन्तव्यः, अणत्वं भवति वन इत्यस्य नकारस्य। आम्रवणम् इत्येव प्रयोगः कर्तव्यः, आम्रवनम् इति न कर्तव्यम्, इति न वक्तव्यम्, आम्रवणम् इत्येव प्रयोगः साधुः। तदनन्तरं कार्ष्यशब्दः पठितः, एवं खलु? तद्विषये अस्माभिः चर्चा कर्तव्या वर्तते। कार्ष्यस्य वनं, कार्ष्यः नाम वृक्षविशेषः एव, तदेव अविशेषेण मध्ये मध्ये आदाय कानिचन उदाहरणानि उक्तानि, तावदेव। कार्ष्यवणं, कार्ष्याणां वनं कार्ष्यवणम् इति। अत्र कश्चन विशेषः अस्ति अपि। किं कथयति तत् पश्यन्तु। मूले कथयति इहेति, मूले किं कथयति? इह षात् परत्वात् णत्वम् इति। षात् परत्वाण्णत्वम् अर्थात् षकारः अत्र नकारस्य णत्वं कर्तुं निमित्तभूतः भवति, रेफः न। रेफः कुतः न? यतः रेफः यदि तत्र निमित्तरूपः गृहीतः णत्वाय, तर्हि षकारेण व्यवधानं स्यात्। तस्य तु अट्कुप्वाङ्नुम् इत्येतेषु अन्तर्भावः न भवति। कस्य? षकारस्य। तदेव कथयति अग्रे, व्याख्यातारं पश्यन्तु। कार्ष्यवणम् इत्यत्र षकारात् परत्वेन अणत्वं न तु रेफात् परत्वमादाय। कुतः कथयति? अडादिभिन्नषकारेण व्यवधानादिति भावः। नाम अडादिभिन्नः यः षकारः वर्तते तेन अत्र व्यवधानं भवति, अतः। एवं किल? एतेन कार्ष्येति तालव्यषकारमध्यमपाठः अप्रामाणिकः इति सूचितम्। नाम केचन अत्र तालव्ययुक्तं षकारमपि पठन्ति, अथवा क्वचित् तथा पाठः दृश्यते। क्व? कार्ष्येत्यस्य स्थाने कार्ष्य इति दृश्यते। सः पाठः असाधुः, अप्रामाणिकः इत्यपि ग्रन्थकारेण अत्र ध्वनितं। नाम मूर्धन्ययुक्तः एव कार्ष्यशब्दः अत्र वर्तते। तच्छब्दयुक्तश्च अत्र सूत्रस्य पाठः अवगन्तव्यः इत्यर्थः। कथयति? तथा सति निमित्ताभावात् णत्व असम्भवात् इति।
एवं खलु। कार्ष्यवनं यदि कार्ष्यवनमिति उच्येत तत्र युक्तिः वर्तते। कार्ष्यवनमिति पाठः यदि उच्येत, कार्ष्यति पाठः उच्येत, तर्हि तु तालव्येन शकारेण तत्र व्यवधानम् अस्ति खलु। तालव्यः शकारः यदि तत्र स्यात् तर्हि तु णत्वं कदापि न स्यात्। कुतः? तत्र कार्ष्यति इत्यत्र तालव्यस्य शकारस्य वचने कृते णत्वं कर्तुं निमित्तं किं ग्राह्यं? रेफः खलु। परन्तु रेफनकारयोः मध्ये अत्र शकारेण व्यवधानं खलु कृतं वर्तते। अतः कदापि तत्र णत्वमेव न स्यात्। अतः णत्वस्य अप्राप्तिरेव स्यात्। अतः एतया युक्त्या ज्ञायते यद् अत्र मूर्धन्ययुक्तः पाठः एव वर्तते इत्यर्थः। एवं किल। अतः एव उक्तवान् तथा सति निमित्ताभावात् णत्व असम्भवात् अट्कुवाङ् भिन्नेन शकारेण व्यवहिततया रेफस्य तन्निमित्तत्व असम्भवात् इति। नाम शकारः अट्कुवाङ्नुम् इत्यादिषु नान्तर्भवति। अतः तेन शकारेण व्यवधानं क्रियेत, तेन शकारेण व्यवहिततया रेफस्य तन्निमित्तत्व असम्भवात्। नाम रेफः निमित्तरूपः न भवति। किमर्थं? णत्वार्थं। शकारेण व्यवधानं खलु करिष्यते। अतः कार्ष्य इति तालव्ययुक्तः यः पाठः स पाठस्तु प्रामादिकः एव इति उच्यते, अथवा अप्रामाणिकः इत्येव। तत्र युक्तिर्नास्ति इत्यर्थः। अग्रे यद्यपि अन्यानि उदाहरणानि सर्वाणि उक्तवान् अस्ति एषः, परन्तु वयं क्रमशः साधयन्तः स्मः। अस्तु, अग्रे कः शब्दः? खदिरशब्दः। तर्हि खदिराणां वनं खदिरवनम्, एवं किल। यथा पूर्वं षष्ठीसमासादिकृतं तद्वद् अत्रापि खदिर्वणं। पूर्वपदे रेफः तत्र निमित्तं भवति णत्वाय। तदनन्तरं खदिर्शब्दानन्तरं कः शब्दः वर्तते? पीयूक्ष इति शब्दः। पीयूक्षोऽपि कश्चन वृक्षविशेषः। पीयूक्षा इति स्त्रीलिङ्गे तत्। अस्तु, पीयूक्षा इति वृक्षविशेषस्य नाम। अतः पीयूक्षाणां वनम् अथवा पीयूक्षायाः वनं। पीयूक्षा इति एकवचनं यदि आश्रयणीयं तर्हि जातित्वे एकवचनं वक्तव्यं। वृक्षेषु अपि कश्चन विशिष्टः जातिः, अथवा बहुवचनत्वेनपि तत्र प्रयोगः भवितुम् विग्रहः भवितुम् अर्हति। पीयूक्षाणां वनं। तर्हि तत्र पीयूक्षावन इत्यवस्थायां पीयूक्षा इत्यत्र षकारः भवति निमित्तरूपः। तत्कारणात् वन इत्यस्य नकारस्य णत्वं भवति। अतः पीयूक्षावणम् इति रूपं सिद्ध्यति। एवं खलु। इति क्रमशः अस्माभिः उदाहरणानि साधितानि। व्याख्याता कथयति, पश्यन्तु अन्ते। निर्वणम्, अन्तर्वणं, शरवणम्, इक्षुवणं, प्लक्षवणम्, आम्रवणं, खदिर्वणं, पीयूक्षावणं। नाम इति इमानि अपि उदाहरणानि अस्माभिः ज्ञातव्यानि इत्यर्थः। एवं खलु। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। वस्तुतः वनशब्दविषये एषः विशेषः उच्यमानः वर्तते, यस्य च व्यवस्था वनं पुरगा इत्यतः आरब्धा। अग्रिमे सूत्रेपि वनशब्दमादाय एव णत्वविचारः उच्यमानः वर्तते। तर्हि अग्रिमं सूत्रं प्रविशामः। णत्वविधायकमेव सूत्रं वर्तते। सूत्रं भवति एवं: विभाषौषधिवनस्पतिभ्यः इति। विभाषा प्रथमाविभक्तेः एकवचनं, ओषधिवनस्पतिभ्यः इति पञ्चमीविभक्तेः बहुवचनं भवति। एवं किल। ओषधयश्च वनस्पतयश्च
ओषधिवनस्पतयः तेभ्यः ओषधिवनस्पतिभ्यः इतरेतरयोगद्वन्द्वसमासोऽत्र भवति। तत्र वनं पुरगा इत्यादिना सूत्रेण वनम् इत्यनुवर्तते। पूर्वपदात् संज्ञायामकः इत्यस्मात् पूर्वपदात् इत्यनुवर्तते। अटकुपुमाङ्नं व्यवायेपि इति समग्रम् अपि अनुवर्तते। रसाभ्याम्णोनः इति अनुवर्तते। समानपदे इति विहाय समानपदे इति नानुवर्तते। संहितायाम् इति अधिकारः अस्ति एव। किं कथयति व्याख्याता? वनस्य णत्वमिति मूले किमुक्तम्? एभ्यः एभ्यः केभ्यः इति चेत् ओषधिवनस्पतिभ्यः। वनस्य नाम ओषधिवाचकेभ्यः अथवा वनस्पतिवाचकेभ्यः शब्देभ्यः परतः वनशब्दः यदि भवति तर्हि तस्य वनशब्दस्य तत्र नकारस्य णकारः भवति इत्यर्थः, णत्वं भवति इत्यर्थः। तत्र सूत्रार्थः व्याख्यात्रापि उच्यमानः वर्तते सरलीकृत्य। ओषधिवनस्पतिभ्यः परस्य वनस्य यः नकारः तस्य णत्वं वा इत्यर्थः। नाम तस्य विकल्पेन णत्वं भवति इति अर्थः अत्र ज्ञातव्यः। ततः कथयति ओषधिभ्यः उदाहरति इति कथयति। नाम अत्र औषधिवाचकेभ्यः शब्देभ्यः आदौ वनशब्दस्य णत्वस्य उदाहरणानि वक्ष्यन्ते। तदनन्तरं वनस्पतिवाचकेभ्यः शब्देभ्यः वनशब्दस्य उदाहरणानि वक्ष्यन्ते। किं दूर्वावणम् इति उदाहरणं खलु साधितं। दूर्वा इति शब्दः औषधिवाचकः, बहुषु रोगेषु उपयुज्यमानः औषधिविशेषः। अतः कथं विग्रहः कर्तव्यः इति चेत् दूर्वाणां वनं इति षष्ठीसमासः प्रातिपदिकसंज्ञा सुबुलुक् दूर्वा वन इति लभ्यते। ततः विभाषौषधिवनस्पतिभ्यः इत्यनेन विकल्पेन णत्वम्। अतः दूर्वा वणम् इत्यपि साधु, अपि च दूर्वा वनम् इत्यपि साधु। एवं किल। किं कथयति? ओषध्यः फलपाकान्ताः इत्यमरः। नाम तत्र औषधीनां परिगणनं यत्र अमरकोशे कृतं वर्तते तत्र दूर्वा अपि औषधत्वेन परिगणिता वर्तते। अतः कोशे तत्र द्रष्टुं शक्यते। अस्तु, अग्रे कथयति अथ वनस्पतिभ्यः उदाहरति। इदानीं वनस्पतिवाचकेभ्यः उदाहरति। किं? शिरीषवणम्। तत्र कथं विग्रहः? शिरीषाणां वनं। शिरीषः नाम वृक्षविशेषः वनस्पतित्वेन व्यवह्रियते। अतः शिरीषाणां वनं शिरीषवनं। तत् षष्ठीसमासः प्रातिपदिकसंज्ञा शिरीषवन इति लभ्यते। तत्र विकल्पेन णत्वं शिरीषवणम् इत्यपि भवति, शिरीषवनम् इत्यपि भवति। केन? विभाषौषधिवनस्पतिभ्यः इत्यनेन सूत्रेण। समीचीनम्। अत्र उदाहरणे कञ्चन विशेषं कथयन्नस्ति व्याख्याता। पश्यामः। यद्यपि यः पुष्पैर्विना फलति स एव उदुम्बरादिवनस्पतिः। नाम यस्य फलनम् अथवा अङ्कुरणम् अथवा वर्धनं पुष्पैः विना एव भवति, नाम पुष्पाणि यस्मिन् नोत्पद्यन्ते इति, तादृशः उदुम्बरादिः एव वनस्पतिः इत्युच्यते। कुतः? तत्र
वाक्यम् उद्धरति प्रामाण्येन किं वानस्पत्यः फलैः पुष्पातैः अपुष्पात् वनस्पतिः। वानस्पत्यः फलैः पुष्पातैरपुष्पाद् वनस्पतिः इति नाम अपुष्पात् वनस्पतिः इत्युक्तं किल। इत्युक्तेः एषा उक्तिः कोशोक्तिः वा अथवा कस्यचित् अन्यस्य ग्रन्थस्य उक्तिः वा एतदर्थं तु द्रष्टव्यम् इत्युक्तम्। अग्रे उच्यते शिरीषवृक्षश्चायं पुष्पफलवानेव, नाम अत्र तु पुष्पाणि उत्पद्यन्ते एव। क्व शिरीषवृक्षः इति न वनस्पतिः। तर्हि यदि वनस्पतिवाचकत्वं शिरीषशब्दस्य नास्ति तर्हि कथं कथम् अत्र णत्वं समाधेयं, नाम औषधिवाचकत्वात् वा अथवा वनस्पतिवाचकत्वात् वा। तर्हि कथयति तत्र तथापि वनस्पतिशब्देन अत्र वृक्षसामान्यं विवक्षितं तावदेव। वनस्पतिशब्देन अत्र वृक्षसामान्यस्यैव ग्रहणं कर्तव्यम् इति कथयति। एवं खलु। तदेव तत्त्वबोधिन्यामपि एवं कथयन्नस्ति किं ननु वानस्पत्यः फलैः पुष्पातैरपुष्पाद् वनस्पतिः इति अमरकोशे अस्ति। इति अमरकोशात् यस्य पुष्पं विनैव फलप्रादुर्भावः सः वनस्पतिः स च उदुम्बरादिः। शिरीषस्तु न तथा, तस्य पुष्पफलोभयसत्वात्। अतः अणत्वम् इह कथमिति चेत् अत्राहुः किमाहुः वनस्पतिशब्देन अत्र वृक्षमात्रम् उपलक्ष्यते तावदेव। अत्र सामान्येन वृक्षस्यैव ग्रहणं तावदेव, नान्यस्य कस्यचित्। सः फलवान् भवतु वा न वा भवतु इति तत्र विचारः नास्ति। दूर्वा तु न वृक्षः, अतः तस्याः तु औषधित्वेन परिगणनं कृतम्। अतः अत्र णत्वं भवितुम् अर्हति। अग्रे किं कथयति व्याख्याता बालमनोरमाकारः अतएव लुपियुक्तवद्व्यक्तिवचने इति सूत्रे भाष्ये शिरीषवणम् इत्यत्र शिरीषे वनस्पतित्वं व्यवहृतम् इति दिक्। अतः एव तत्र तादृशः प्रयोगः दृश्यते शिरीषवणम् इति। अतः णत्वमादाय एव तत्र शिरीषे वनस्पतिवाचके शिरीषे पूर्वपदे सति वनस्य णत्वयुक्तः प्रयोगः तत्र दृश्यते। तत्त्वबोधिनिकारः अपि इदमेव कथयति पश्यन्तु। अत्र च लुपियुक्तवद्व्यक्तिवचने इति सूत्रस्थं भाष्यं लिङ्गं भवति, नाम ततः अयं सिद्धान्तः ज्ञातः भवति इति। तत्र भाष्यस्थं विचारमपि उपस्थापयति। तत्र हि व्यक्तिवचने किं शिरीषाणाम् अदूरभवः ग्रामः शिरीषाः तेषां वनं शिरीषवणम् इत्यत्र णत्वे कर्तव्ये वनस्पतित्वम् अपि अतिदिश्येत इत्युक्तं। तच्च शिरीषाणां वनस्पतित्वे सङ्गच्छते नान्यथेति दिक् सत्यं महाभाष्येण स्पष्टता भवति। नाम अत्र वनस्पतिशब्देन वृक्षसामान्यग्रहणं तावदेव। सः फलवान् भवतु वा न वा भवतु इति नास्ति विचारः तत्र। अतः वनस्पति इत्यनेन वृक्षाणामपि ग्रहणं भवति इत्यपि अस्माभिः बुद्धौ स्थापनीयम् इत्यर्थः। समीचीनं भवतु। अग्रे अत्र वार्तिकम् एकं वर्तते, तद्रक्ष्यामः। किमस्ति वार्तिकम्? द्व्यच्-त्र्यज्भ्यामेव। वार्तिकस्य पदच्छेदः द्व्यच्-त्र्यज्भ्याम् इति पञ्चमीविभक्तेः द्विवचनम्। एव अव्ययपदम्। द्वौ अचौ यस्मिन् यस्य वा सः द्व्यच्, त्रयः अचः यस्मिन् यस्य वा सः त्र्यच्, द्व्यच् च त्र्यच् च, द्व्यच् त्र्यचौ
ताभ्यां द्व्यच् त्र्यज्भ्याम् इति। अत्र बहुव्रीहि गर्भ इतरेतरयोगद्वन्द्वसमासः वर्तते। कः अर्थः वार्तिकस्य इति चेत् पश्यन्तु व्याख्यातारं। परस्य वनस्य णत्वं वाच्यमिति शेषः। नाम पूर्वपदमत्र कीदृशं स्यात्? द्व्यच् स्यात् अथवा त्र्यच् स्यात्। नाम तस्मिन् स्वरद्वयमेव भवेत् अथवा स्वरत्रयमेव भवेत्। ततोपि अधिकम् अस्ति चेत् णत्वं न भवति इति। यथा अस्माभिः उदाहरणानि दृष्टानि। दूर्वा इत्यत्र अच्द्वयमेव वर्तते। दकारात् परतः ऊकारः एकः, तत्र वकारात् परतः च आकारः अपरः। एवमेव शिरीषवणम् इत्यत्रापि शिरीष इत्यत्र इति एषः शब्दः त्र्यच् एव। इकारः प्रथमः अच्, ईकारः द्वितीयः अच्, अकारः तृतीयः अच्। अतः एव वणम्, अतः एव वणम् इति नाम णत्वं भवति इत्यर्थः। कथयति नेह। किम् उपरि पश्यन्तु। देवदारुवनं नाम इदं प्रत्युदाहरणं वर्तते। देवदारुणां वनम् अथवा देवदारुणः वनं। तत्र देवदारु यद्यपि वनस्पतिवाचकं पदम् अथवा वनस्पतिवाचकः शब्दः, तत्र निमित्तमपि वर्तते रेफः, तथापि णत्वं न भवति। कुतः? द्व्यच्-त्र्यज्भ्यामेव इति नियमात्। अत्र देवदारुशब्दे चत्वारः अचः वर्तन्ते। चतुरच् एषः वर्तते। चत्वारः अचः यस्य सः चतुरच्। अतः दकारानन्तरम् एकः अस्ति एकारः, पुनः वकारानन्तरम् अपरः अकारः, पुनः दकारानन्तरम् अपरः आकारः, पुनः रेफानन्तरम् अपरः उकारः। एवम् आहत्य अत्र चत्वारः अचः भवन्ति। अतः वार्तिकारम्भसामर्थ्यात् तत्र णत्वं न भवति। अतः देवदारुवनम् इत्येव तत्र व्यवह्रियते, णत्वं न भवति इत्यर्थः। अतः वनस्पति तत्र औषधिवनस्पतिभ्यः शब्देभ्यः वनशब्दः यदि परतः भवति, तत्र च णत्वप्रसङ्गः यदि भवति, तर्हि अवश्यम् इदम् अवधानं कर्तव्यं यत् पूर्वपदं तत्र औषधिवाचकम् अथवा वनस्पतिवाचकं यद् वर्तते तद् द्व्यच् अथवा त्र्यच् एव स्यात्। चतुरच् अथवा ततोपि अधिकाच् न स्यात्। एवं किल? इति एतद् वार्तिकगतविशेषः। अग्रे वार्तिकान्तरमत्र वर्तते। इरिकादिभ्य इति मूले पश्यन्तु। इरिकादिभ्यः प्रतिषेधो वक्तव्यः। नाम इरिकादि कश्चन गणः, तस्मिन् गणे पठितेभ्यः शब्देभ्यः तत्र निषेधः वक्तव्यः इत्यर्थः। एवं किल? तत्र इरिकादिगणः यः वर्तते तस्य गणस्य एकवारं दर्शनं कर्तव्यम्। एवं किल? नाम एतेव शब्दाः तत्र सन्ति। इरिका, मिरिका, तिमिरा इति शब्दाः तत्र पठ्यन्ते इरिकादिगणे। यदि वयं वार्तिकदिशागणपाठं पश्यामः गणपाठे, तर्हि तत्र उच्यते एभ्यः परस्य वनस्य णत्वप्रतिषेधः इत्यर्थः। अतः नाम इरिका, मिरिका, तिमिरा इत्यादयः शब्दाः तदेव औषधिवाचकाः अथवा तत्र वनस्पतिवाचकाः वा भवितुम् अर्हन्ति। नाम एकप्रकारकः घासविशेषः भवति।
औषधिषु अन्तर्भावः भवितुम् अर्हति। अतः तस्मात् णत्वस्य सर्वथा प्रतिषेधः एव उच्यते। अतः इरिकाणां वनम् इरिकावनम् इत्येव, अथवा इरिकायाः वनम् इरिकावनम् इत्येव, णत्वं न। एवमेव मिरिकायाः वनं मिरिकावनम् इत्येव, अथवा अन्यदुदाहरणं किमुक्तं, तिमिरायाः वनं तिमिरावनम् इत्येव। तदेव सस्यविशेषाः एव एते, येषाम् अन्तर्भावः तत्र औषधिषु वा वनस्पतिषु भवितुम् अर्हति। वनस्पतिषु तु प्रायः न स्यात्, यतः वनस्पतिशब्देन अत्र वृक्षविशेषाः वृक्षसामान्याः गृहीताः, एते तु वृक्षत्वेन न प्रसिद्धाः शब्दाः। अतः अत्र नकारस्य णत्वं न भवति इत्यर्थः। समीचीनम् इति एतावान् विशेषः भवति, एतत् सूत्रगतः, एतत् वार्तिकगतश्च। अद्यतनपाठः अत्रैव उपसंह्रियते। अग्रिमं णत्वविधायकं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः, पाठस्य मङ्गलम् अत्रैव। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च एषः 28 पाठः अत्र समाप्तः भवति।